इदानीं सम्मानितातिथयः अस्माकं संयुक्ताः सन्ति। प्रोफेसर वनमाली विश्वाल महोदयाः ते विनिवेद्यन्ते स्वमङ्गलवचोभिः अस्मान् उपकुर्वन्तु अनुगृह्णन्तु। विश्वाल महाभागाः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमः सभाभ्यः केंद्रीय संस्कृत विश्वविद्यालयेन विशिष्य अस्माकं भोपाल परिसरेण समायोजितेऽस्मिन् नवसंवत्सर महोत्सवे समुपस्थितानां तत्र भवतां समेषां महानुभावानां स्वागतम् अभिनन्दनं च करोमि। अस्य महोत्सवस्य अध्यक्षाः सम्मान्याः विश्वविद्यालयस्य कुलपतयः भोपाल परिसरे तथा अन्येषु परिसरेषु समुपस्थिताः समेपि मुख्यातिथयः विशिष्टातिथयः सारस्वतातिथयः अस्माकं परिसराणां समेपि मान्याः निदेशकाः अधिष्ठातारः आचार्याः प्राध्यापकाः छात्राश्च अस्मिन् नवसंवत्सर महोत्सवे विशिष्य अस्माकं ज्योतिर्विदाचार्यैः संवत्सरस्य वैशिष्ट्यम् अधिकृत्य राशिफलम् अधिकृत्य तथा ग्रहणम् अधिकृत्य व्याख्यानानि प्रदत्तानि वर्तन्ते। समयः स्वल्पः वर्तते, मत्कृते 5 निमेषाः एव प्रदत्ताः सन्ति। अहं ज्योतिर्विदपि नास्मि, अतः स्वल्पेन कालेन पद्यपञ्चकेन स्ववक्तव्यम् उपस्थापयामि। नमोस्तु नवदुर्गाभ्यः चैत्रस्मिन् नवरात्रके नवदेव्यः प्रकुर्वन्तु नववर्षे च मङ्गलम्। नवसंवत्सरश्चायं भारतीयोऽस्ति सर्वथा आङ्ग्लसंवत्सरस्त्वत्र केवलं व्यावहारिकः। सर्वत्रापेक्ष्यते चाद्य भारते भारतीयता, भोपालात् भोजपञ्चाङ्गात् शुभारम्भोऽप्यजायत। विश्वविद्यालयस्यात्र प्रयासोऽपि विशिष्यते रामसंवत्सरश्चेति संवत्सरः प्रवर्तितः। अस्माकं यत् भोजराज पञ्चाङ्गः इदानीं प्रवर्तितः तत्र आद्यः रामसंवत्सरः इति उल्लेखः वर्तते इति भवन्तः सर्वे जानन्ति। नववर्षे नवोत्साहः प्रेरणाः वै नवाः। नववर्षे नवोत्साहः प्रेरणाः वै नवाः। नवहर्षो नवोल्लासः नवप्राणाः तनु। नवसंवत्सरारम्भे प्रतिज्ञातुं च शक्यते कुर्महे नवकार्याणि नवसङ्कल्पपूर्वकम्। शैक्षिकं च नवं कार्यं नवशोधपरायणं सर्वविधं च तत्कार्यं छात्राणाम् उपकारकम्। समयः स्वल्पः वर्तते, अन्येपि वक्तारः सन्ति, अतः एतदेव उक्त्वा विरमामि विस्तरात्। धन्यवादः। उत्तमानि पद्यानि उपस्थापितानि अस्माकं सम्मानितातिथिभिः।